वेंकटाद्रि समं स्थानं ब्रह्मांडे नास्ति किंचन वेंकटेश समो देवो न भूतो न भविष्यति వెంకటేశాయ నమః. వేం అంటే పాపములు, కట అంటే హరించేవాడు. అలాంటి కలియుగ ప్రత్యక్ష దైవమైనటువంటి శ్రీ వెంకటేశ్వర స్వామి వారి యొక్క సన్నిధానంలో శుక్ల యజుర్వేద పారాయణం కాన్వశాఖ ఇష్టి అధ్యాయాలన్నీ కూడా జరుగుతున్నాయి. ఈ వేదాన్నంతా కూడా విని అందరూ కూడా భక్తులందరూ కూడా తరించవలసిందిగా కోరుతున్నాం. వందేహం మంగళాత్మానం భాస్వంతం వేద విగ్రహం యాజ్ఞవల్క్యం మునిశ్రేష్టం జిష్ణుం హరిహర ప్రభం జితేంద్రియం జితక్రోధం సదా ధ్యానపరాయణం ఆనందనిలయం వందే యోగానందమునీశ్వరం ఏవం ద్వాదశ నామాని త్రికాళే యః పఠేన్నరః యోగీశ్వర ప్రసాదేన విద్యావాన్ ధనవాన్ భవేత్. వేదాంతవేద్యం సకలాగమద్యం సదా దయా సింధుమనంతరూపం శ్రీయాజ్ఞవల్క్యం పరిపూర్ణచంద్రం శ్రీమద్గురుం నిత్యమహం నమామి. దేవి దాదాతు నః హర్యమణం బృహస్పతిమింద్రం దానాయ చోదయాత్. వాచం విష్ణుర్గో సరస్వతీ గో సవితారం చ వాజినం పావకానః సరస్వతీ వాజేభిర్వాజనీవతి. యజ్ఞం వస్తు ధియా వాసుః ఓం ఏదమాగన్మదేవయజానం పృథివ్యా యత్ర దేవాసో అజోషంత విశ్వే ఋక్సామాభ్యాగ్నో సంతరంతో యజుర్భిరాయస్పోషేణ సమిషామాదేమా. ఇమా ఆపశ్యమో మే సంతు దేవీ రోషాధే ప్రాయస్వస్వధీతే మైనగ్గో హిగ్గోసి. ఆవో అస్మాన్ మాతరః శుంధయంతు ఘృతేనానో ఘృతః పునంతో విశ్వగాహిరిప్రం ప్రవహంతి దేవీ రుదిరాభ్యః పోతయేమి. దీక్షా తపసో
शिवच्चो मे देहि रुद्रस्य कनेन कासि चक्षुर्दा आसि चक्षुर्मे देहि चित्पतिर्मा पुनातु वाक्पतिर्मा पुनातु देवो मा सविता पुनात्वच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः तस्याते पवित्रपते पवित्रा भूतस्य यत्कामः पुनेदच्छागेयम् आवो देवास ईमहे वामम् प्रयत्यध्वरे आवो देवास आशिषो यज्ञयासो हवामहे स्वाहा यज्ञम् मनसः स्वाहोरन्तरिक्षात् स्वाहा द्यावा पृथिवीभ्यां स्वाहा वाताराभे आगोच्ये प्रयुरेज्ञये स्वाहा मेधायै मनसे ज्ञये स्वाहा दीक्षायै तपासे ज्ञये स्वाहा सरस्वत्यै पुष्टे ज्ञये स्वाहा आवो देवीर्बृहतीर्विश्वशम्भवो द्यावा पृथिवी पूर्वन्तरिक्षा बृहस्पतये हविषा विधेम स्वाहा विश्वो देवस्य मेतुर्मत्तो पुरीतसख्यम् ईश्वराय ईशुध्यदिद्युम्नं वृणेत पुष्यसे स्वाहा रक्षामयो शिल्पे स्थस्ते वामरभेदे मापातम् आस्य यज्ञस्योतृजाः शर्मासि शर्मा मे यच्छ नमस्ते अस्तु मम हिग्गोऽसि ऊर्गस्याङ्गिरस्योर्णं व्रता ऊर्जं मे यच्छ सोमस्य नीविरासि विष्णो शर्मासि शर्म यजमानस्य इन्द्रस्य योनिरसि जुषस्य कृषिस्क्रोधी उत्स्रायस्व वनस्पत ऊर्ध्वमा पाह्यग्नो हासः आस्य यज्ञस्योतृजाः व्रतं गृह्णुत व्रतं गृह्णुत व्रतं गृह्णुत अग्निर्ब्रह्माग्निर्यज्ञो वनस्पतिर्यज्ञयाः दैवीं धियं मनामहे सुवृणीकामभीष्टाये वर्चोदान् विश्वधाय सक्तो सुतीर्धानो असद्वसे ये देवा मनो
मीव अनागसस्वदन्तु देवीरमृता रता वृथाः इयन्ते यज्ञिया तनोरपो वञ्चामिनः प्रजा अग्रोः मुजस्वाहा पृथिवीमावीशत पृथिव्या सम्भव अग्रे त्वग्गोऽसु जागृहे भयग्गोऽसु मन्दिषीमहि रक्षानो अप्रायुच्छन् प्रबुधे पुनस्कृधि पुनर्मनः पुनरायुर्महागात् पुनश्चक्षुः पुनः श्रोत्रम् महागात् पुनः प्राणः पुनरात्मा महागात् वैश्वानरो अनद्धस्तनोप अग्निर्मा पातु दुरितावद्यात् त्वमग्ने व्रतपासि देव आमर्त्येष्वा त्वं यज्ञेष्वेद्याः रास्वेयत्सोमा भूयो देवो नः सविता वसो दातावस्वादात् येषा ते शुक्रतनो रेतत्वर्चस्तया सम्भावभ्राजम् गच्छ जूरासि धृता मनसा जुष्टा विष्णवे तस्यास्ते सत्यसर्वस प्रसवे तनुयन्त्रमासीय स्वाहा चन्द्रमासि शुक्रमस्य मृतमसि वैश्वदेवमासि चिरासि मनासि धीरासि दक्षिणासि क्षत्रियासि यज्ञयास्य धीतिरस्युभयतशीष्णी सा नः सुप्राची सुप्रातीची भवा मित्रस्त्वा परिबध्नीता पूषाध्वानस्वात्मिन्द्रायाध्यक्षाय अनुत्वा माता मन्यतामनो पिता नो भ्राता सगर्भ्यो नो सखा सयोध्याः सा देवी देवमच्छेन्द्राय सोमम् रुद्रस्त्वावर्तयतु स्वस्ति सोमा सखा पुनरेः वस्वस्य दीतिरस्यादित्यासि रुद्रासि चन्द्रासि बृहस्पतिष्ट्वा सुम्नेरम् नातु रुद्रो वसुभिराजागे आदित्यास्त्वामूर्धन्नादिघर्मिणे भयजाने पृथिव्याः इळायास्पदमासि घृतवस्वाहा अस्मे रामस्वास्मे
इति मे सोमाय ब्रूयात् एष ते जागतो भाग इति मे सोमाय ब्रूयात् छन्दोमानानाग्रो साम्राज्यं गच्छतादिति मे सोमाय ब्रूयात् अस्माकोऽसि शुक्रस्ते गृह्याः विचितस्त्वा विचिन्वन्तु अहित्यं देवग्नो सावितरमोऽन्यो कविक्रतुमर्चामि सत्यसामग्नो रत्नधामभिप्रियं मतिं कविम् ऊर्ध्वायस्यामतिर्भा अविद्युतत्सवीमनिहिरण्यपाणिरमिमीत शुक्रदुःकृपा स्वाहा प्रजाभ्यस्त्वा प्रजास्त्वानुप्राणन्तु प्रजास्त्वानुप्राणी चन्द्रन्त्वा चन्द्रेण क्रीणामि शुक्रेणामृतामृतेन सग्मे देगोरस्मेते चन्द्राणि तवादस्तनोरासि प्रजापतेर्वर्णाः रमेण पशुना क्रियते सहस्रपोषं पूजेयम् मित्रो न येहि सुमित्रधनिन्द्रस्योरुमावि सदक्षिणम् उशन्नुषन्दग्गस्योरस्योरम् स्वानभ्राजाङ्घारे बम्भारे हस्तसुहस्तकृशालो ये देवः सोमक्रयाणास्तां रक्षध्वं मावो दभङ्ग परिवाग्ने दुश्चारितास्माधस्वमासुचारिते भजा उदायुषा स्वायुषोऽवस्थामरुतामनो प्रतिबन्धामवद्महि स्वस्तिगामनेहसम् येन विश्वा परिद्विषो वृणक्ति विन्दते वसो आदित्यास्त्वगस्य नित्ये आसीन अस्तभ्राद्या वृषभो अन्तरिक्षममीमीतमरिमाणम् पृथिव्याः आसीद्विश्वा भुवनानि सम्राट् विश्वेत्तानि वरुणस्य व्रतानि वनेषु व्यन्तरिक्षं तथा नमजमर्वत्सुपय उश्रियासु हृत्सक्रतं वरुणो विक्ष्वग्निं दिवि सूर्यमनधात् सोममद्रौ सूर्यस्य चक्षुरारो आग्नेरक्षः कनीनागा यत्रेतासे भिलीयासे प्रजामानो विपश्चिता एदं दूर्वाहो युध्येथ मनश्रु अवीरहणो ब्रह्मचोदनो स्वस्ति यजमानस्य गृहान् गच्छतम् भद्रो मे प्रक्षापस्व भुवस्पते विश्वान्यभिधामानि मात्वा परिपरिणो विधन्मा
गृहान् गच्छतन्नो सद्गस्कृतम् नमो मित्रस्य वरुणस्य दक्षासे महो देवाय तदृतज्ञो साभर्यता दूरे दृशे देवजाताय केतवे दिवस्पुत्राय सूर्याय जज्ञोसता वरुणस्योत्कम्भ नमसि वरुणस्य स्कम्भसर्जानि स्थः वरुणस्य रथसदन्यसि वरुणस्य रथसदा नमसि वरुणस्य रथसदा नीमासीदा या ते धामानि हविषाय जन्त्रिता ते विश्वा परिभूरस्तु यज्ञम् गजस्पान प्रदरानः सुवीरो वीरः प्रजारासो मधुर्या अग्नेस्तनूरासि विष्णवे त्वा सोमस्य तनूरासि विष्णवे त्वा अतिथेरादित्यमासि विष्णवे त्वा सेनाय त्वा सोमभृते विष्णवे त्वाग्नये त्वा राजस्पोषदे विष्णवे त्वा अग्नेर्जनित्रामसि वृषाणौ स्तः उर्वश्यस्यायुरासि पुरोरव असि गायत्रेण त्वा छन्दासा मन्थाभित्रेष्टोभेन त्वा छन्दासा मन्थाभिजागातेन त्वा छन्दासा मन्थामि भवातन्नः समानसौ सचेतसा रेपसौ यज्ञोदिष्टम् यज्ञपाठ्यम् जातवेदसौ शिवो भवतमद्यनः अग्निश्चारति प्रविष्ट ऋषीणाम् पुत्रो अभिजस्ति भावः सरस्यो नः सुयजाय देवेभ्यो हव्यग्नोऽसदमप्रायुच्छन् स्वाहा आपादये त्वा गृह्णामि परीपतये त्वा गृह्णामि तनोरत्रे शाक्वराय शक्मन्नोदिष्टाय अनाधृष्टमस्य न दृश्यन् देवानामोजाः अनाभिजस्त्यभिजस्ति अनभिजस्तेऽन्यम् अञ्जासा सत्यमुपागेशग्नो सुविते माधाः अग्ने व्रतपास्त्वे प्रातपाः यादव तनोर्यज्ञो सामयिया मम तनोरेषा सात्वयि सह नो व्रतपदे व्रतान्यनो मे दीक्षापतिर्मन्याथमनुतपस्तपस्पतिः अग्नोऽसुरग्नो दृष्टे देव सोमाप्याय कारिन्द्रायैकधनविधे आदोभ्यमिन्द्रप्यायात्ममिन्द्रायप्यायस्व आप्याययास्मान् सखीन् संज्ञाभेद
मुद्रुतामसीया स्थानाय प्रेषे भगाय रथव्रोतवादिभ्यो नमो दिवे नमः पृथिव्यै यादे अग्नेयस्य यातनोर्वर्धिष्ठागः परेष्ठा उग्रं वचो अपावधीत् त्वेषं वचो अपावधीत् स्वाहा याते अग्नेरजस्य यातनोर्वर्धिष्ठागः परेष्ठा उग्रं वचो अपावधीत् त्वेषं वचो अपावधीत् स्वाहा याते अग्ने हरीशया तनोर्वर्धिष्ठागः परेष्ठा उग्रं वचो अपावधीत् त्वेषं वचो अपावधीत् स्वाहा तप्तायानि मेसि वित्तायानि मेसि आदान्मान्यथितमवादान्मानथितम् विदेरग्नेर्नभो नामाग्ने अङ्गिर आयो नानाम्नेहि योऽस्यां पृथिव्यामसि यत्तेन दृष्टं नाम यज्ञयन्तेन त्वादाधे विदेरग्नेर्नभो नामाग्ने अङ्गिर आयो नानाम्नेहि यो द्वितीयस्यां पृथिव्यामसि यत्तेन दृष्टं नाम यज्ञयन्तेन त्वादाधे विदेरग्नेर्नभो नामाग्ने अङ्गिर आयो नानाम्नेहि यस्तृतीयस्यां पृथिव्यामसि यत्तेन दृष्टं नाम यज्ञयन्तेन त्वादाधे विदेरग्नेर्नभो नामाग्ने अङ्गिर आयो नानाम्नेहि अनुत्वा देववीदये सिग्गुह्यासितमत्नसाहि देवेभ्यः कल्पस्व सिग्गुह्यासितमत्नसाहि देवेभ्यः शुन्धस्व सिग्गुह्यासितमत्नसाहि देवेभ्यः शुम्भस्व शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोषाधयः शान्तिः वनस्पतयः शान्तिः शान्तिरेव शान्तिः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिया श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् हर